अयं गस् नायरः शुनकः एव कुक्कुरः अत्र डल्लास् मध्ये निवसति। पश्यतु अत्र संस्कृतं जानाति सः। पश्यतु एतस्य नाम अस्ति गस् नायरः। एषः तु अहम् एतस्मात् बिभेमि, अतः एतस्य कारणेन अहमेकं लघु सुभाषितम् अहं रचितवान्। शुनकात् रक्षेत्, शुनकात् बिभेमि, रक्षेत् शिथिलबन्धनात्, मम हस्तेन दातव्यम् इति वदति प्रसादः। पश्यतु, सः तु अत्र एव तिष्ठति, सः जानाति एव अहम् एतस्मात् बिभेमि इति। अतः पश्यतु, तत्र एव शान्तरूपेण एषः तिष्ठति। धन्यवादः।